ଆଜ୍ଞା ଜୟ ଜଗନ୍ନାଥ। हरि बोल हरि हरि बोल हरि हरि बोल। हरि बोल हरि हरि बोल हरि हरि बोल। देखो हवामहे वसोमम् श्रीमन्महासरस्वत्यै नमः। पावकाना सरस्वतीं वादेभिर्वादिनीवतीं यज्ञमष्टोधियावासः चोदायत्रीशोऽनृतानां चेतन्ति सुमतीनां यज्ञं दधे सरस्वतीं महो अर्णः-सरस्वती प्रचेतयति हेतूनां धियो विश्वा विराजति। प्रणो यच्छत्पर्यमा प्रपूषा प्रसरसाय कर्मणि आप्यायद्भवगन्या इन्द्राय भागं प्रजाबोधना। हरि बोल हरि हरि बोल हरि हरि बोल। भारमाते यज्ञ पौत्रभारसेतम् वसो पवित्रमसि सतधारन्वसो पवित्रमसि सहस्राधारम् देवस्मासमेता पुनः सतधारेण शुक्वा कामदक्षाः सा विस्वायुस्ता विश्वगर्मा सा विस्वधायाः इन्द्रस्य तुवा भागः तानकमेविसनो हवियक्तो रक्षसुवा अग्ने व्रतपते व्रतं चारिष्यामि तच्छाकेयं तन्मे राध्यताम्।